अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा स्थिरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भाः नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियाणि कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेन कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं धर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तः सङ्गः समाचर। सह यज्ञाः प्रजा सृष्ट्वा पुरुषोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्टकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत। इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानः प्रदायैभ्यः यो भुङ्क्ते स्तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापाः ते पचन्त्यात्मकारणात्। अन्नाद्भवति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धिं ब्रह्माक्षरसमुद्भवं तत्त्वं सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रतिवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामा मूढं पार्थ स जीवति। तस्यास्त्यमरतिरेवस्य आत्मतृप्तश्च मानवः आत्मनैव च सन्तुष्टो तस्य कार्यं न विद्यते। तस्य कृते नार्तो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। मादसक्तः सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पूरुषः। कर्मण्यैव हि संसिद्धिम् आस्तिकाजनकाजयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि।